येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्माकं गणे एक लकारार्थस्य मम ह्यः परह्यः यः वर्गः आसीत् तस्य घण्टात्रयस्य वर्गः अस्ति। तद् लकारपरिचयः इति विषयः तदा यूट्यूब् मध्ये अप्लोडेड् अस्ति। अहं तद् गणे स्थापितवान् अस्मि। अस्माकं तद्धितप्रकरणस्य यदा भवन्तः समयं प्राप्नुवन्ति चेत् द्रष्टुं शक्नुवन्ति। 100 स्लैड्स् उपयुज्य तत् पूर्णं विस्तृतं विवरणं दत्तमस्ति। घण्टाद्वय 100 उपरि स्लैड्स् सन्ति तत्र पीपीटी। मासत्रयस्य कालांशत्रयस्य विवरणमस्ति तद्। एकैकघण्टा इति कालांशत्रयं तत्र विशेषतया लट् लङ् अनन्तरम् आशीर्लिङ् विधिलिङ् लृट् लकार पञ्चलकाराणां सामान्यपरिचयः चतुर्षु गणेषु। प्रथम चतुर्थ षड् सप्त चतुर्षां गणानां सामान्यपरिचयः तत्र अस्ति। तदेक कश्चन भीमपराक्रमः आसीत्। पुनः शतृशानचित्तस्यापि अस्ति। तदनन्तरं प्रेषयिष्यामि, तद् न प्राप्तं मया। हलन्तरूपाणां परिचयः इत्यपि एकः वर्गः आसीत्। दिनद्वयम् आरात्रं वर्गः आसीत्। अस्तु, इदानीम् अस्माकं विषयः कुत्र वयं स्मः इदानीम्? एकनिमेषः। अस्माकं नवीनं प्रकरणम् अद्य आरम्भणीयमस्ति। अद्यतनप्रकरणं ठञधिकारे कालाधिकारप्रकरणम् इति अस्माकं नवीनः विषयः। कालाधिकारप्रकरणं सूत्रसङ्ख्या 1736। इदानीं वयं ठञधिकार अन्तर्गत कालाधिकारः इति अत्र किं भवति? कालः अत्र अधिकारः भवति। कालः इति मुख्यतः कालः इति विषयः भवति। अत्र ठञधिकारस्य अन्तर्गत कालाधिकारप्रकरणं। तत्र ठञ् प्रत्ययः एव औत्सर्गिकः प्रत्ययः नाम ठञ् प्रत्ययः एव भवति। एतद् वस्तुतः प्राग्वतीयप्रकरणस्य अन्तर्गतप्रकरणम् अस्ति। प्राग्वतीयप्रकरणस्य प्राग्वतीयप्रकरणं तु इदानीम् अग्रे भविष्यति। तर्हि प्राग्वतीयप्रकरणस्य अन्तर्गतविषयः, तन्मध्ये ठक् प्रत्ययः आगतः उत्सर्गरूपेण। ठक् प्रत्ययस्य कार्यं तत्र ठञ् प्रत्ययस्य अपवादरूपेण आसीत् ठक् प्रत्ययः। स विषयः इदानीं समाप्तः। इदानीं ठक् ठकादिप्रत्ययानाम् अनुवृत्ति इदानीम् अत्र सम्भवः नास्ति इति कृत्वा ठञ्ः एव आधिकारिकः प्रभावः अत्र भवति इति। अर्ह्यार्थेषु निरूपितेषु तद ऊर्ध्वं ठकादिप्रत्ययानाम् अनुवृत्तेः असम्भवात् प्राग्वदीयः ठञेव अनुवर्तते इत्यर्थः। प्राग्वदीय ठञेव अनुवर्तते इति मनोरमायाम् एतत् सर्वं मया उक्तं विवृतम् अस्ति। अतः तद्धिते प्राग्वतीये ठञधिकारे कालाधिकारः निरूप्यते। अतः परं ठञेव इति। आर्हीयेषु अर्थेषु प्राग्वदीयः ठञ अपवादा आर्हीयाः ठकादयः आर्हीयार्थेषु निरूपितेषु तद ऊर्ध्वं ठकादिप्रत्ययानाम् अनुवृत्तेः असम्भवात् प्राग्वदीये ठञेव अनुवर्तते इत्यर्थः। तत्र एवं तत्र उक्त्वा इदानीं वयं साक्षात् प्रकरणस्य आरम्भं कुर्मः। तत्र प्रथमं सूत्र अतः परं ठञेव इति। इतः परं ठञेव अधिकारः भवति इति आशयः। प्रथमं सूत्रम्, एतत् सूत्रं वयं तत्र किञ्चित् एकवारम् अहम् एतस्य सूत्रस्य उल्लेखं कृतवान् पूर्वम्। एतत् सूत्रमस्ति पारायण तुरायण चान्द्रायणं वर्तयति इति अग्रिमं सूत्रं। पारायण तुरायण चान्द्रायणं वर्तयति इति सूत्रम्। पारायण तुरायण चान्द्रायणं वर्तयति इति अर्थे
तत्र एतत् सूत्रं पारायणं वर्तयति वर्तयति इति शब्दः अस्ति तत्र तत्र सूत्रस्य अर्थः एवमस्ति द्वितीयान्तेभ्यः तत्र किं भवति द्वितीयान्तेभ्यः पारायणादिशब्देभ्यः वर्तयति इत्यर्थे ठञ् प्रत्ययः स्यात् इत्यर्थः ठञ् प्रत्ययः स्यात् इत्यर्थः तत्र वर्तयति इति तत्र प्रयोगः कृतः अस्ति वर्तयति इत्युक्ते आवृत्तिं करोति इत्यर्थः वर्तयति इत्यस्य आवृत्तिं करोति इत्यर्थः तस्य वर्तयति इति उच्यते यदा पारायणिकः पारायणं वेदाध्ययनं पारायणं नाम वेदाध्ययनं भवति तद् वर्तयति आवर्तयति इत्यर्थे यः करोति सः पारायणिकः इति प्रयोगः भवति तर्हि सूत्रार्थः स्पष्टः तत्र तत् इति द्वितीय ठञ् अधिकारः ठञ् इति तत्र औत्सर्गिकः प्रत्ययः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च सूत्रार्थः स्पष्टः द्वितीयान्तेभ्यः पारायण तुरायण चान्द्रायण इति शब्देभ्यः वर्तयति इत्यर्थे ठञ् प्रत्ययः भवति इति प्रथमम् उदाहरणं पारायणिकः छात्रः इति प्रथमम् उदाहरणं तत्र दत्तम् अस्ति पारायणिकः छात्रः इति पारायणं नाम किमस्ति पारायणं नाम वेदाध्ययनं तद् वर्तयति आवर्तयति इत्यर्थे पारायणिकः छात्रः गुरौ तु अध्येतरि नायं प्रत्ययः अनभिधानात् इति गुरौ नास्ति तत्र एवमस्ति यः छात्रः पठति तस्यैव अयं शब्दः भवति तर्हि पारायणशब्दात् यदा पुरातनकाले एतद् गुरुकुलेषु एवं सम्प्रदायः आसीत् एवं तत्र यः विद्वांसः तत्र भवन्ति ते श्रोत्रियाः इत्युच्यन्ते पुरातनकाले ते श्रोत्रियाः इत्युच्यन्ते तेषां वस्तुतः भवति संहितापाठः पदपाठः क्रमपाठः जडापाठः अनन्तरं खनपाठः इत्यादि वैदिकमन्त्राणां भिन्न आवर्तनप्रकारः अस्ति सस्वर आवर्तनप्रकाराः भवन्ति तद् वस्तुतः तस्य नाम पारायणम् इति सामान्यतः श्रावणमासे अथवा भाद्रपदमासे तत्र उपाकर्मकरणं भवति तदनन्तरं पुनः वेदपारायणं कुर्वन्ति इति श्रावणमासादारभ्य इति पुरातन कश्चन एवं सङ्कल्पः भवति छात्रावस्थायां तस्मिन् काले तत् पारायणं करणीयम् इति अस्ति श्रावणभाद्रपद मासानन्तरं तर्हि एवं शब्दः अस्ति पारायणशब्दः पारायणशब्दात् पारायणिकः छात्रः इत्यर्थे अर्थात् गुरोः निरीक्षणे यः आवृत्तिं करोति सः बालकः छात्रः पारायण ठञ् इक आदेशः यस्य इति चेत् अकारलोपः पारायणिकः इति रूपं भवति तौरायणिकः इति अपरं रूपं तुरायणम् अर्थात् संवत्सरसाध्य इष्टि तदेव तुरायणम् इति एकवर्षकालपर्यन्तं दीर्घः यागः तुरायण इति यद् इष्टि अस्ति यागः अस्ति तद् पौर्णमासयागस्य आधारेण एकः विकृतियागः अस्ति तुरायण इति स्वर्गकामः एतं यज्ञं करोति इति अस्ति तुरायण इति तत्र स्वर्गकामस्य यज्ञः अस्ति एषः कात्यायनसौधसूत्रे प्रतिपादितमस्ति वैशाखशुक्ले अथवा चैत्रशुक्लपञ्चमीतः एतस्य आरम्भः भवति तदनन्तरं संवत्सरं यावत् यजते संवत्सरपर्यन्तं चलति एतत् तुरायणो नाम यागः यज्ञः तौरायणिकः यजमानः तस्य यागस्य यजमानः भवति तौरायणिकः तुरायणं यज्ञविशेषः तं वर्तयति तौरायणिकः यजमानः इति अस्ति तुरायणं वर्तयति तत्र अस्ति तुरायणं यज्ञविशेषः तं वर्तयति इति तौरायणिकः
यजमानः इत्यर्थः, यजमानः इत्यर्थः। तत्र एवमस्ति, पश्यतु, तर्हि तुरायणशब्दात् ठञ् प्रत्ययः भूत्वा आदिवृद्धिः भूत्वा तौरायणिकः इति अस्तु, इक आदेशः। अपरम् अस्ति चान्द्र। इदानीं ठञ् प्रत्ययस्य प्रक्रियाम् अहं न वदामि। ठञ् प्रत्ययस्य प्रक्रिया इदानीं कट् भवन्तः करणीयम्। इदानीम् आं तद् भवन्तः सर्वे जानन्ति। इदानीम् अग्रिममस्ति अग्रिमं किमस्ति? चान्द्रायणिकः। चान्द्रायणिकः तत्र एकः धार्मिकः व्रतः वा प्रायश्चित्तात्मकः तपश्चर्या अस्ति चान्द्रायणम् इति। चान्द्रायणं तत्र एवं नियमः अस्ति, तदेकः प्रायश्चित्तकर्म अस्ति। यदा अमावासी दिवसे आरभ्य एकैकग्रासः, अमावासी दिवसे उपवासः भवति तस्य, तदनन्तरं निराहारं कृत्वा एकैकचन्द्रकलायाम् एकैकदिवसे एकैकग्रासः भोजनं वर्धयति, करोति। प्रथमदिवसे एकग्रासः, द्वितीयग्रासे द्वितीयग्रासः इति एवमेवमेवं कृत्वा कृत्वा तत् प्रायश्चित्तं करोति। तदेकः सम्प्रदायः। सर्वविधव्रताः शरीरे भोजनस्य उपरि चलन्ति, अर्थात् सर्वव्रताः भोजनम् आधारीकृत्य एव चलन्ति। चान्द्रायणिकः इति तत्र साबुदाना व्रतः अपि अस्ति, चान्द्रायणव्रत इव। चान्द्रायणिकः इति, चान्द्रायणिकः इति यः चान्द्रायणं करोति, सः चान्द्रायणं यः करोति इति सः किं भवति? चान्द्रायणिकः इत्युक्ते चान्द्रायणं वर्तयति, चान्द्रायणं वर्तयति इति चान्द्रायणशब्दात् ठञ् प्रत्यये चान्द्रायणिकम् इति। अग्रिमं सूत्रं संशयमापन्नः। संशयमापन्नः इति तादृश बहवः छात्राः भवन्ति। संशयमापन्नः इति सांशयिकः। संशयः विषयीभूतः अर्थः इति अर्थः। तत्र संशयविषयीभूतः अर्थः इति किं भवति? तत्र सूत्रार्थः कथं भवति? संशयम् अस्मिन् अर्थे, अर्थात् संशयमापन्नः इत्यर्थे संशयशब्दात् द्वितीयान्तात् ठक् स्यात् इति सूत्रार्थः। अत्र किमपि नास्ति, विशेषं किं विशेषरूपेण किमपि नास्ति। तद्धिताः ज्ञाप्रातिपदिका सर्वं भवति, ठञ् प्रत्ययः भवति, संशयमापन्नः। तर्हि सूत्रार्थः मनोरमायां दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। अस्मिन् अर्थे इत्युक्ते संशयम् आपन्नः इत्यर्थे संशयशब्दात् द्वितीयान्तात् ठक् स्यात् इत्यर्थः। ठक् स्यात् इत्यर्थः। अस्मिन् अर्थे संशयशब्दात् द्वितीयान्तात् ठक् स्यात् इत्यर्थः। अत्र आपन्न इति कर्तरिक्तः। आपन्नशब्दस्य विवरणं दत्तं, तत् कर्तरिक् कृतप्रत्ययान्तः शब्दः आपन्नः इति। तत्र किमस्ति? संशयविषयः, संशयविषयभूतो अर्थः सांशयिकः। अर्थात् यः किं भवति तस्य एवं तत्र उदाहरणं पश्यतु। सांशयिकः इति उदाहरणं तत्र अस्ति, यत्र संशयः भवति। तत्र यदा उदाहरणं वस्तुतः सांशयिकः इति यस्मिन् विषये संशयः भवति तद्भवति। यः संशयं वारं वारं यः संशयं करोति सः सांशयिकः इति प्रयोगः नास्ति, अहं विनोदार्थम् उक्तवान्। वस्तुतः अत्र सांशयिकः इति यदा स्थाणुर्वा पुरुषो वा इति प्रयोगः भवति। स्थाणुर्वा पुरुषो वा, तर्हि स्थाणु तत्र सांशयिकः अस्ति, अर्थात् तस्मिन् विषये संशयः अस्ति, संशयमापन्नः तत्र। अर्थात् अयं स्थाणुः वा अथवा पुरुषो वा इति संशयः जातः, तर्हि तादृशप्रयोगः भवति। अर्थात् यस्मिन् विषये तत्र संशयः भवति, संशय आधारे अथवा संदिग्धरि न अयं प्रत्ययः इति। अर्थात् तत्र यत्र संशयः भवति तत्र नास्ति, अर्थात् यस्य तत्र संशयविषयीभूतः इत्यर्थः। संशयस्य यः विषयीभूतः अस्ति सः सांशयिकः। संशयः स्थाणुः अथवा पुरुषो वा, तर्हि संशयस्य विषयीभूतः अस्ति अत्र स्थाणुः, तर्हि स्थाणुः अत्र सांशयिकः इति।
तेन कारणेन तत्र तस्य अर्थः एवमस्ति संशयम् अथवा सन्देहास्पद संशयम् आपन्नः इत्यर्थे संशयशब्दात् संशयिक यदा स्थाणुं दृष्ट्वा सन्देहः भवति अयं स्थाणुः वा अथवा पुरुषः वा एतादृशपरिस्थितौ स्थाणु सांशयिकः इत्युच्यते परन्तु अमरकोशकारः संशयमापन्न मनसः अपि संशयिकः इति उक्तवान् अस्ति अमरकोशस्य अपि उदाहरणं तत्र अस्ति कुत्रचित् किं भवति तत्र संशयमापन्नमानसः सांशयिकः इति संशयापन्नमानसः सांशयिकः इत्यपि प्रयोगः अस्ति अर्थात् यः संशयम् अनुभवति यस्य मनसि संशयः अस्ति सोऽपि संशयिकः इति अमरकोशकारस्य प्रयोगः अस्ति तदेव तत्र दत्तम् अमरस्तु सांशयिकः संशयापन्नमानसः इत्याह इति अस्तु नाम अग्रे गच्छामः तावत्पर्यन्तम् योजनं गच्छति इति अग्रिमं सूत्रं योजनं गच्छति इत्यर्थे योजनं गच्छति इति तत्र विठ्ठन्यधिकारः तद्धिताहज्ञाप्रातिपदिकादिति सर्वं भवति तत्र द्वितीया समर्थ योजन इति प्रातिपदिकात् गच्छति इत्यर्थे ठञ् प्रत्ययः स्यात् इत्यर्थः किमस्ति योजनम् इति द्वितीया समर्थ द्वितीयान्त अत्र अस्ति द्वितीयान्त योजन शब्दात् गच्छति इत्यर्थे ठञ् स्यात् द्वितीयान्तात् योजन शब्दात् गच्छति इत्यर्थे योजनं गच्छति दूरं गच्छति इत्यर्थे तत्र एतस्मिन् अर्थे तत्र किं भवति ठञादि प्रत्ययाः भवन्ति इत्यर्थः यौजनिकः इति प्रयोगः यौजनिकः इत्युक्ते यौजनिकः इत्यस्य कः अर्थः यः कोऽपि योजनं गच्छति योजना नाम चार्कोस् एक योजनं तर्हि योजनं गच्छति इति यौजनिकः तावत् दूरपर्यन्तं यद् गच्छति तत् योजनं गच्छति इति यौजनिकः एतद् विहाय अन्येषां केषाञ्चन शब्दानामपि वार्तिकैः अत्र उपस्थाप्यते तत्र एकं वार्तिकमस्ति क्रोश शत योजन शतयोः उपसंख्यानम् इति तत्र एकमस्ति क्रोशशतं योजनशतम् एतयोरपि गच्छति इत्यर्थे ठञ् प्रत्ययः भवति इति वक्तव्यम् इति वार्तिकम् कौ शब्दौ क्रोशशतम् इति शब्दः क्रोशशतं गच्छति अथवा योजनशतं गच्छति इत्यर्थेपि क्रोशशतशब्दात् अनन्तरं योजनशतशब्दात् किं भवति ठञ् प्रत्ययः भवति इति क्रोशशतं गच्छति इत्यर्थे क्रौशशतिकः योजनशतं गच्छति इत्यर्थे यौजनशतिकः इति रूपं यौजनशतिकः क्रोशशतशब्दात् अनेन वार्तिकेन ठञ् प्रत्ययः आदिवृद्धि तर्हि क्रौशशत इक क्रौशशतिक योजनशत इति अनेन वार्तिकेन ठञ् प्रत्ययः योजन तत्र यौजन आदिवृद्धि यौजनशतिक इतोपि एकं वार्तिकमस्ति ततो अभिगमनमर्हति च इति वक्तव्यम् ततः अभिगमनम् अर्हति इति च वक्तव्यम् इति अर्थात् क्रोशशतं गच्छति इति न क्रोशशताद् अभिगमनम् अर्हति इत्यर्थे क्रोशशताद् अभिगमनं नाम आह्वानं क्रोशशताद् आह्वातुं शक्यते इत्यर्थे अभिगमनं नाम आह्वानम् अभिगमनम् अर्हति आह्वातुम् अर्हति इत्यर्थे
आह्वातुमर्हति बुलानयोग्य इत्यर्थे आह्वातुमर्हति क्रोशशतात् अभिगमनम् अर्हति पञ्चम्यन्तशब्दः भवति खलु ततः क्रोशशतात् ततः इत्यर्थः भवति तत्र ततः इति पञ्चम्यर्थः भवति तत्र इदानीं वयं पूर्वम् उक्तवन्तः द्वितीयार्थः आसीत् अस्मिन् वार्तिके पञ्चम्यर्थः भवति क्रोशशतात् अभिगमनम् अर्हति क्रोशशतात् अभिगमनम् अर्हति इत्यर्थे क्रौशशतिकः भिक्षुः अपरमस्ति यौजनशतिकः आचार्यः अर्थात् योजनशतात् आहूतुं योग्यः आचार्यः यौजनशतिकः योजनशतात् अभिगमनम् अर्हति इति यौजनशतिकः प्रक्रिया मध्ये भेदः नास्ति केवलम् अर्थे भेदः अस्ति इति वार्तिकद्वयम् उक्त्वा अग्रिमं सूत्रं पथः ष्कन् इति अग्रिमं सूत्रम् पथः ष्कन् गच्छति इत्यर्थे एव अस्ति गच्छति इत्यर्थः अनुवर्तते अत्र गच्छति इत्यर्थे अनुवर्तते तत् तद्धिताः ज्ञाप्रतिपदिकात् इति सर्वम् द्वितीया समर्थ पथिन् इति प्रातिपदिकं पथिन् प्रातिपदिकात् गच्छति इत्यर्थे ष्कन् प्रत्ययः भवति षकारः इत् भवति षिद्गौरादिभ्यश्च इति सूत्रनिमित्तम् सूत्रार्थः दत्तः द्वितीयान्ताद् पथिन् शब्दाद् गच्छति इत्यर्थे ष्कन् स्यात् इत्यर्थः मनोरमायाम् अस्ति द्वितीयान्ताद् पथिन् शब्दाद् गच्छति इत्यर्थे ष्कन् स्यात् इत्यर्थः ष्कन् स्यात् ष्कन् स्यात् इत्यर्थः सूत्र तत्र उदाहरणं तत्र शः ङीषर्थः इति उक्तं सूत्रे शः ङीषर्थः इति उक्तं शः ङीषर्थः शो ङीषर्थः इत्युक्ते षिद्गौरादिभ्यश्च इति सूत्रेण ङीष् प्रत्ययनिमित्तम् उदाहरणं पश्यतु पन्थानं गच्छति इति पथिकः पन्थानं गच्छति इति पथिकः पथिन् इति शब्दः पथिन् शब्दात् क ष्कन् ष्कन् मध्ये षकारः इति भवति कन् ककारः भवति पथि न नकारस्य लोपः पथिन् इत्यत्र नकारस्य लोपः तर्हि पथिक पथिक इति पुल्लिङ्गशब्दः षित् कारणेन स्त्रीलिङ्गे ङीष् प्रत्ययः भवति चेत् स्त्रीलिङ्गे स्त्रीत्वविवक्षायां पथिकी इति रूपं भवति पथिका इति रूपं न भवति पथिकी इति रूपं भवति पथिकः पुल्लिङ्गे पथिकी स्त्रीलिङ्गे किं जातं रे सिम्रन् भवती किम् अन्धकारे उपविशति विद्युत् गता अत्र एवं वा अस्तु आयाति आयाति पन्थोणः पन्थो न नित्यम् इति अग्रिमं सूत्रम् पन्थो न नित्यम् पन्थानं नित्यं गच्छति इत्यर्थे तत्र न प्रत्ययः भवति यदा तत्र नित्यं गच्छति इति अर्थः विशेषार्थः भवति पूर्वार्थः तु सामान्यमस्ति अत्र तु किञ्चित् विशेष अर्थः भवति कः अर्थः भवति अर्थात् नित्यपदं तत्र योज्यमस्ति नित्यं गच्छति इति अर्थात् द्वितीयान्त पथिन् इति प्रातिपदिकात् तत्र किं भवति पथिन् इति शब्दस्य स्थाने तत्र किं किम् अनुवर्तते इति पश्यतु एकवारं पथः इति अनुवर्तते गच्छति इति अनुवर्तते गच्छति इति अनुवर्तते तदनन्तरं तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि सर्वं तत्र भवति तर्हि अत्र
पथः इत्यस्य स्थाने पन्थ इति आदेशः भवति। अनन्तरं किं किं भवति तत्र द्वितीयान्तात् पथिन् शब्दात् गच्छति इत्यर्थे न क्षम्यतां पथ इत्यर्थे नित्य गच्छति इत्यत्र अन्वितं प्रत्ययार्थं तत्र द्वितीयान्तात् पथिन् शब्दात् नित्यं गच्छति इत्यर्थे न प्रत्ययः स्यात् प्रकृतेः पन्थादेशः च इति मनोरमायां तस्य अर्थः दत्तः। मनोरमायां पश्यतु अत्र द्वितीयान्तात् पथिन् शब्दात् नित्यं गच्छति इत्यर्थे न प्रत्ययः स्यात् प्रकृतेः पन्थ आदेशः च इति सूत्रार्थः। किं किं भवति पथिन् शब्दात् नित्यं गच्छति इत्यर्थे पथिन् शब्दात् पन्थ आदेशः भवति। पन्थ इति आदेशः भवति। तदनन्तरं कः न प्रत्ययः च भवति। न प्रत्ययः अपि भवति। पान्थः इति रूपं भवति। पान्थः इति शब्दः श्रुतपूर्वः शब्दः। पान्थः इति एवमस्ति। पन्थानं नित्यं गच्छति इत्यर्थे पान्थः इति प्रयोगः। पान्थः मूलशब्दः पथिन् पथि इति भवति। तत्र पान्थ इति आदेशः। पान्थ पन्थ आदेशः भवति। पथिन् इत्यत्र पन्थ आदेशः भवति। पन्थ आदेशस्य पुनः आदिवृद्धि नित् अस्ति। तर्हि पान्थ यस्य चकारलोप पान्थ सुप्रत्यय विसर्गे पान्थः। स्त्रीलिंगे पान्था इति भवति। अजाद्यदष्टाप् पान्था इति भवति। पान्था इति स्त्रीलिंगे टाप् प्रत्ययान्तः शब्दः। गच्छति इत्यर्थः अनुवर्तते। उत्तरपथेन आहृतं च इति अग्रिमं सूत्रम्। उत्तरपदेन आहृतं च इति गच्छति इति विषयः अनुवर्तते। तदनन्तरं पुनः गच्छति इति विषयः अनुवर्तते। किं किम् अनुवर्तते तत्र ठञ् इति अनुवर्तते। गच्छति इत्यर्थे तृतीया समर्थ उत्तरपथशब्दात् आहृतम् अनन्तरं गच्छति इति अन्य अर्थद्वये चकारग्रहणेन तत्र आहृतम् इत्युक्ते आनीतम् इत्यर्थे। आहृतं नाम आनीतम् इत्यर्थे। तदनन्तरं गच्छति इत्यर्थे च चकारग्रहणेन गच्छति इत्यर्थः अपि अत्र योजनीयः। तर्हि गच्छति इत्यर्थे च ठञ् प्रत्ययः स्यात्। उत्तरपथशब्दात् किं किं भवति इति उत्तरपथशब्दात् तृतीयान्तात् आहृतम् इत्यर्थे गच्छति इत्यर्थे च ठञ् स्यात् इत्यर्थः। मनोरमा अत्र सामान्यतः सर्वत्र मनोरमा एव शरणं सूत्रार्थविवरणनिमित्तं। तत्रैव पश्यतु उत्तरपथशब्दात् तृतीयान्तात् आहृतम् इत्यर्थे गच्छति इत्यर्थे च ठञ् प्रत्ययः स्यात् इति। ठञ् प्रत्ययः स्यात् इति अर्थः। तत्र किमस्ति उत्तरपथेन गच्छति इति। उत्तरपथम् उत्तरभागस्य यः मार्गः भवति उत्तरपथेन आहृतम् अथवा उत्तरपथेन गच्छति इत्यर्थे औत्तरपथिकः इति रूपम्। उत्तरपथेन आहृतम् अथवा उत्तरपथेन गच्छति। उत्तरपथेन गच्छति इति उत्तरपथेन आहृतम् उत्तरपथेन गच्छति इति औत्तरपथिकः। औत्तरपथिकः इति रूपं भवति। तर्हि तत्र ठञ् प्रत्ययः भवति। उत्तर औ इति भवति स्पष्टम्। आहृतप्रकरणे वारिजङ्गलस्थलकान्तारपूर्वात् उपसङ्ख्यानम् इति। आहृतप्रकरणे यदा एकं वार्तिकमस्ति तत्र वार्तिककारः किं वदति यत्र आहृतप्रकरणे अर्थात् तत्र आहृतविषयः आनीतम् इत्यर्थे वारिपूर्वक
जंगलपूर्वक अर्थात वारी जंगलस्थल कांतारपूर्वक इति वारी तत्र जंगल अनन्तरं कांतारपूर्वक पथिन् शब्दात् ठञ् प्रत्ययः भवति इति वार्तिकस्य अर्थः। किमस्ति पुनरेकवारं वारी तत्र किमस्ति वारी जंगल स्थल कांतार एतत् पूर्वात् पथिन् शब्दात् तृतीयान्तात् आहृतम् इति गच्छति इति च अर्थे ठञ् इत्यर्थः। मनोरमा वार्तिकस्य अर्थः स्पष्टरूपेण मनोरमायां दत्तं। वारी जंगल जंगल इति वनं स्थल स्थलं कांतार वनम् एतत् पूर्वात् पथिन् शब्दात् तृतीयान्तात् आहृतं गच्छति अर्थे ठञ् इति वार्तिकस्य अर्थः। चत्वारः शब्दाः दत्ताः सन्ति। वारी जंगल स्थल कांतार इति शब्दचतुष्टयम्। एतत् पूर्वात् पथिन् शब्दात् वारी पथिन् जंगल पथिन् स्थल पथिन् कांतार पथिन् इति एतेभ्यः किं भवति ठञ् प्रत्ययः भवति। उदाहरणं पश्यामः। यदा वारिपथेन वारिपथो नाम जलमार्गः वारिपथं नाम जलमार्गः वारी जलं जलमार्गः जलमार्गेण आहृतं वारिपथेन आहृतं जलमार्गेण आनीतं वारिपथेन आहृतम् इत्यर्थे वारिपथ शब्दात् ठञ् प्रत्ययः वारिपथ शब्दात् ठञ् प्रत्ययः वारिपथ शब्दात् ठञ् प्रत्यये किं भवति वारिपथ ठञ् इक तत्र वारिपथिकम् इति रूपं भवति। जंगलपथ एवमेवं द्रष्टव्यं। जंगलपथम् इति वन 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 वनमार्गः एवं स्थलमार्गः काननमार्गः कांतार कांतार इति वनमित्यर्थः कांतारमार्गः कांतारपथि इति तत्र कांतारपथि काननपथि। कालात् इति सूत्रम्। इदानीं कालात् इति अधिकारः कालात् इत्यतः प्राक् व्युष्टादिभ्यो अण् इत्यतः प्राक् अधिकारोऽयम् इति सूत्रसंख्या 1761 पर्यन्तम् इदानीं कालाधिकारः भवति। कियत् पर्यन्तं 1761 इति व्युष्टादिभ्यो अण् इति सूत्रमस्ति। व्युष्टादिभ्यो अण् इति सूत्रम् इत्युक्ते व्युष्टादिभ्यो ठञ् विधि प्रकरणम् इति अग्रिमप्रकरणम् आरभते। तदा प्रथमसूत्रमस्ति तत् ठञ् विधि प्रकरणे प्रथमसूत्रं व्युष्टादिभ्यो अण् तावत्पर्यन्तम् इत्युक्ते तत्र च दीयते कार्यं भववत् इति सूत्रपर्यन्तं कालाधिकरणम् अस्ति। कालात् इति अनुवर्तनं कालात् इति अधिकारः।